ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्ये ग्रन्थे तत्र अच्सन्धिप्रकरणं पठन्तः स्मः। अच्सन्धिप्रकरणस्य अस्माकं क्रमे तत्र 30 पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः उरण् रपरः इति सूत्रस्य विचारः कृतः। तत्र आदौ उरण् रपरः इति सूत्रस्य तत्र तावत् या अवतरणिका तस्याः अवतरणिकायाः अस्माभिः स्वरूपं दृष्टम्। अवतरणिकायां दृष्टं यत् कृष्णर्धिः इत्यत्र पूर्वपरयोः स्थाने कः गुणवर्णः स्यात् इति चेत् तत्र एकः एव गुणवर्णः लभ्यते तादृशः येन सह द्वयोः स्थानिनोः नाम अकारस्य ऋकारस्य च एकेन स्थानिना सह उच्चारणस्थानसाम्यं भवति, अपरस्य तु न भवति। अतः कथं तत्र कृष्णर्धिः इत्यस्य रूपस्य सिद्धिः स्यात् तदर्थम् अस्माभिः तत्र सूत्रम् आरब्धं तत्र उरण् रपरः इति। एषैव समस्या तत्र तवल्कारः इत्यत्रापि दृष्टा। तव लुकारः इत्यत्रापि उभयोः स्थाने नाम अकारस्य लु इति वर्णस्य च स्थाने यत्किञ्चित् नाम एकः यः प्रथमः यः स्थाने वर्तते सत्यम् अ इति, तव इत्यत्र वकारोत्तरवर्ती अ इति, तेन सह तत्र किञ्चिदिव साम्यं वर्तते त्रिषु गुणवर्णेषु अ इत्यस्य। परन्तु तत्साम्यं तु न पर्याप्तं भवति, यतः उभयोः स्थाने स एव आदेशः आगन्तुम् अर्हति येन सह पूर्णतया स्थानसाम्यं भवति। अतः अत्र आन्तर्यं पूर्णतया भवतु इति एतदर्थम् उरण् रपरः इति सूत्रम् आगत्य तत्र सहायतां करोति, वदति च। नाम ऋवर्णस्य स्थाने यः विधीयते अण्, सः अण् रपरः सन्नेव प्रवर्तते इति। ततश्च अस्माभिः तत्र संज्ञाप्रकरणे साधितः रप्रत्याहारोऽपि स्मृतः। तेन च अस्माभिः ज्ञातं यत् प्रकृते उः स्थाने अर्थात् ऋकारस्य स्थाने यः अण् भवति, नाम यः अकारः तत्र एकः लब्धः भवति, सः तत्र रपरस्सन्नेव प्रवर्तते। अतः यत्र अ ऋ एतौ द्वौ स्थानिनौ भवतः तत्र स्थानसाम्यात् रेफशिरस्कः एव अर् इति आदेशः भवति, अर्थात् रेफं परतः स्वीकृत्य एव अर् इति आदेशो भवति। एवञ्च यत्र स्थानिनौ तवल्कारः इत्यत्र अकारः लुकारः इति द्वौ स्थानिनौ भवतः तत्र नाम उभयोः स्थाने अल् इति आदेशः भवति इत्यर्थः। अतः उभयोः स्थाने अल् इति आदेशेन तत्र तवल्कारः इति रूपं सिद्धं भवति। स्थानसाम्यात् तत्र रेफं परतः स्वीकृत्य अप्रवर्तते अथवा अण् प्रवर्तते, तत् अपि च स्थानसाम्यमेव दृष्ट्वा तत्र लकारं परतः स्वीकृत्य तत्र अणः प्रवृत्तिः भवति इति। अणुषु अपि नाम अणुवर्णेष्वपि अस्माभिः केवलस्य अ इति आदेशस्य उदाहरणं दृष्टं। यत्र अस्य ऋकारस्य स्थाने इकारस्य उदाहरणम् अस्माभिः लप्स्यते, तत्रापि सः इकारः ईरूपः अण् तत्र रपरसन्नेव प्रवर्त्स्यति। यत्र च अस्य ऋवर्णस्य स्थाने उ इत्यस्य उदाहरणं वयं द्रक्ष्यामः, तत्रापि सः उ रूपः अण् रपरसन्नेव प्रवर्त्स्यति। अतः तत्सम्बद्धानि उदाहरणानि अस्माभिः अग्रे तत्र पठिष्यन्ते। अत्र
सद्यः तु उरण् रपरः इत्यस्य समग्रतया पूर्णतया अर्थः अस्माभिः सम्यक्तया अवगन्तव्यः। अवगत्य च अस्माभिः अनयोः द्वयोः उदाहरणयोः उरण् रपरः इति परिभाषाबलात् आदुगुणः इत्यस्य सूत्रस्य प्रवृत्तिः अस्माभिः सुष्ठुतया ज्ञातव्या। वस्तुतः आदुगुणः इत्यस्य एव इदं सर्वमपि व्याख्यानम् अथवा व्यवस्थापनम् इति। समीचीनम्। एवञ्च अस्माभिः तत्र गतपाठे व्याख्यायाम् अन्तिमा पङ्क्तिः पठिता यत् त्रिषु गुणेषु प्रसज्यमानेषु अकारस्य अणोरेफः अकारस्य अणः नाम अकाररूपः यः अणः अण तस्य स्थाने किमुच्यते त्रिषु गुणेषु प्रसज्यमानेषु अकारस्य अणः रेफलकारशिरस्कतया तस्य अर् अल् इत्येवमात्मकस्य अकारांशे स्थानीभूतेन अकारेण रेफांशे ऋकारेण लकारांशे लकारेण च स्थानसाम्यात् तत्र अकार ऋकारयोः स्थाने अर् एव भवति, अकार लुकारयोः स्थाने अल् एव भवति इति अस्माभिः तत्र पठितम्। ततश्च इतः अग्रे अस्माभिः पठनीयं वर्तते। एवञ्च अच्सन्धिप्रकरणस्य अस्य 31 पाठः अग्रे भवत्यारब्धः। अस्तु, किं कथयति पश्यन्तु। एकारौकारौ तु गुणौ न भवतः। एवं किल, नाम गुणवर्णेषु एकारोऽपि अस्ति ओकारोऽपि वर्तते, तौ तु अत्र गुणौ न भवतः, नाम गुणत्वेन न तत्र प्रवर्तेते। कुतः इति चेत् तयोः ऋकारेण लकारेण ऋकारेण लुकारेण च स्थानसाम्याभावात् इत्यर्थः। नाम ऋकारस्य उच्चारणस्थानं तु मूर्धा, तत्तु अनयोः कस्यापि न वर्तते, न तु एकारस्य वर्तते न च ओकारस्य वर्तते। एवञ्च कथयति लुकारस्य उच्चारणस्थानं दन्ताः। दन्ताः इति उच्चारणस्थानं तु न तु एकारस्य वर्तते न च ओकारस्य वर्तते। एवं खलु, एदैतोः कण्ठतालौ ओदोतोः कण्ठोष्ठम् इत्येव खलु अस्माभिः पठितम्। अतः तयोः तु अत्र प्रवर्तनम् एव न भवति इति अग्रे कथयति। न च एकारः ओकारश्च कथं रपरौ न स्याताम् इति वाच्यम्। एवं खलु, नाम गुणवर्णेषु तत्र एकारः अपि रपरः सन् प्रवर्तेत, ओकारोऽपि रपरः सन् प्रवर्तेत, अथवा कथम् अनयोः रपरत्वं न स्वीक्रियते इति न वक्तव्यम्। कुतः न वक्तव्यं तत् अग्रे उच्यते। पूर्वेण एव णकारेण ह्यत्र अण् गृह्यते, नाम अत्र अण् यः वर्तते सः पूर्वेण एव णकारेण गृह्यते। क्व उरण् रपरः उः अण् रपरः इति। परेण णकारेण तु एकत्र एव गृह्यते। एवं किल, तच्च क्व अणुदितसवर्णस्य च प्रत्ययः इत्यत्र तत्र उक्तम्। अत्र अणपरेण णकारेण अन्यत्र तु सर्वत्रापि पूर्वेण एव णकारेण इति। तर्हि तत्र अत्र पूर्वेण एव णकारेण अण् गृह्यते, अतः तस्मिन् एकारः ओकारश्च न अन्तर्भवति। अ इ उ एते त्रयः एव वर्णाः अन्तर्भवन्ति। परन्तु परेण णकारेण न गृह्यते इत्यत्र किं विनिगमकम्? भवता उच्यते अणुदितसवर्णस्य च प्रत्ययः इत्यत्र एव अण् परेण णकारेण गृह्यते, नाम लण् इत्यस्य सूत्रस्य यः णकारः तेन णकारेण एव अत्र अण् गृह्यते इति भवता उच्यते। एवं किल, पूर्वेण णकारेण न गृह्यते। एवं मानवः अतः अत्र पूर्वेण
नाम प्रकृते उरण् रपरः इत्यत्र पूर्वेण एवणकारेण गृह्यते परेण णकारेण न गृह्यते इत्यत्र विनिगमकं किम्? भवता एवं यदि उच्यते अणुदितसवर्णस्य इत्यत्र परेण गृह्यते पूर्वेण न गृह्यते, अन्यत्र सर्वत्रापि पूर्वेण एव गृह्यते परेण न गृह्यते इति किं कथनमात्रेण एव वयं सन्तुष्यामः वा? किमपि ऋषिवचनम् अथवा किमपि विनिगमकं काचित् युक्तिः अत्र अस्ति वा न वा? एवं खलु? तर्हि तत्र युक्तिः प्रदर्श्यते अग्रे। किं का युक्तिः प्रदर्श्यते? प्रशास्त्रूणाम् इति युक्तिः प्रदर्श्यते। समीचीनं। तत्र एकं सूत्रं वर्तते। किम्? अप्तृन्द्रुचस्वस्त्रिनप्तृनेष्ट्रि होतृपौत्रि प्रशास्त्रूणाम्। एवं किल? अप्तृन्द्रुचस्वस्त्रिनप्तृनेष्ट्रि तोष्ट्रि क्षत्रि होतृपौत्रि प्रशास्त्रूणां। पुनः वदामि। अप्तृन्द्रुचस्वस्त्रिनप्तृनेष्ट्रि तोष्ट्रि क्षत्रि होतृपौत्रि प्रशास्त्रूणाम् इति तत्र षष्ठाध्यायस्य चतुर्थपादस्य 11 सूत्रं भवति। तत्र प्रयोगः कृतः कः? प्रशास्त्रूणाम् इति प्रयोगः। सर्वान्ते किं श्रूयते? तत्र प्रशास्त्रूणां नाम दीर्घऋकारः श्रूयमाणः अस्ति। अवधानेन पश्यन्तु। तत्सूत्रं पुरतः उद्घाट्य द्रष्टव्यं। तत्र प्रशास्त्रूणाम् इति प्रयोगः कृतः। सः प्रयोगः एव तत्र प्रमाणं भवति। कस्मिन्? यत् उरण् रपरः इत्यत्र तत्र अण पूर्वेण एवणकारेण गृह्यते, परेण णकारेण नैव गृह्यते इति। इत्यत्र पाणिनिना प्रयुक्तः एषः प्रयोगः तत्र प्रमाणं भवति। कः प्रयोगः? प्रशास्त्रूणाम् इति। एवं किल? तदेव उक्तवान् खलु, प्रशास्त्रूणाम् इत्यादि निर्देशात् इत्युक्तं किल? एवं किल? तर्हि तत्र कथयति, किं कथयति? नाम कथम् अयं निर्देशः भवति तदस्माभिः अत्र अवगन्तव्यं वर्तते। नाम अणप्रत्याहारः यः वर्तते सः पूर्वणकारं यावदेव स्वीक्रियते अणुदितसवर्णस्य चाप्रत्ययः इति स्थलं विहाय। समीचीनम्। यदि उरण् रपरः इत्यत्रापि अण इति परेण णकारेण गृह्येत इति चिन्तयन्तु। यदि गृह्येत तर्हि ऋ वर्णः अपि तस्मिन् अन्तर्भवेत् खलु? भवेत् वा न वा? यश्च पूर्वेण णकारेण अणि स्वीकृते नान्तर्भवति। नाम अय्युण् एतावत् अत्रैव अकारेण णकारेण च अण इति प्रत्याहारः स्वीक्रियेत तर्हि तस्मिन् त्रयः एव वर्णाः के? अ इ उ इति तावदेव। ऋ वर्णः तु तत्र नान्तर्भवेत्। परन्तु चिन्तयन्तु, यदि अत्रापि परेण णकारेण तत्र ऋवर्णः गृहीतः, ऋवर्णः परेण णकारः नाम लण् इत्यस्य णकारेण यदि अणप्रत्याहारः अत्रापि स्वीक्रियते, क्व? उरण् रपरः, तर्हि उः स्थाने यः अण् इति उच्यते तत्र अणि ऋ वर्णः अपि अन्तर्भविष्यति। एवं खलु? नाम ऋ इति वर्तते यः वर्णः सः अपि अणप्रत्याहारे अन्तर्भविष्यति। तर्हि तस्य तेन किं भविष्यति चेत् ऋ वर्णस्य स्थाने विधीयमानः यः अण्, एवं खलु? ऋ इत्यस्य स्थाने यः विधीयमानः यः अण् नाम अप्तृन्तृच इत्यत्र प्रशास्त्रूणाम् इत्यत्र यः दीर्घः प्रयुक्तः खलु? कथं? यथा तस्य आदौ रूपसिद्धिम् अवगच्छामः, ततः परम् अत्र कुतः अण इति पूर्वेण एव णकारेण इति विषयः स्पष्टतां याति। अस्माभिः मातॄणां पितॄणाम् इति प्रयोगाः श्रुताः स्युः षष्ठीविभक्तेः बहुवचने। एवं खलु? तत्र दीर्घः ऋ वर्णः भवति, दीर्घः ऋकारः भवति। एवं खलु? तत्र मातृशब्दात् आम् इति प्रत्ययः भवति षष्ठीविभक्तेः बहुवचने। तस्य नुडागमः ह्रस्वनद्यापो नुट् इति मातृनाम् इति। ततः नामी इति एकं सूत्रं, तेन नामी परतः
एवं किल। नामि परतः अजन्तस्य अङ्गस्य दीर्घः भवति। नामि परतः पूर्वं यः स्वरः भवति तस्य दीर्घः भवति, एवं खलु। अतः तत्र पूर्वं यः ऋ वर्णः भवति तस्य दीर्घः जायते। अतः मातॄणाम् इति पश्चात् णत्वमपि भवति अटकुवाङ्मम् इत्यनेन। अटकुवाङ्ना साक्षात् एतेनैव केन रसाभ्यां नोणः समानपदे इत्यनेन। ततश्च एवमेव पितॄणाम् इति भवति। एवमेव अत्रापि सूत्रकारेणापि तथैव अत्र प्रयुक्तं। किम् अत्र प्रशास्तृ इति शब्दः भवति, ततः अग्रे नाम् इति भवति, नाम आम् इति प्रत्ययः आदौ तत्र समुत्पन्नः भवति। तदनन्तरं तत्र तस्य नुडागमः भवति। नुडागमे सति तत्र नुट् इति टित्, अतः आमः आद्यवयवत्वेन तिष्ठति। अतः तत्र प्रशास्तृ नाम् इति। ततः परं नामि इत्यनेन दीर्घः भवति। कस्य दीर्घः भवति? प्रशास्तृ इत्यत्र विद्यमानः यः ऋ वर्णः तस्य दीर्घः भवति। तत्र ऋ इति वर्णस्य एव दीर्घभेदः कः? ऋ इति आयाति। समीचीनम्। अतः प्रशास्तॄणां ततः णत्वे सति प्रशास्तॄणाम् इति रूपम् अस्माकं सविधे लभ्यते। समीचीनम्। इदानीं यदि उरण् रपरः इत्यत्र अण इति परेण णकारेण गृह्येत तर्हि ऋ इति वर्णः यः वर्तते सः ऋ इति वर्णः अपि अणप्रत्याहारे अन्तर्भविष्यति, एवं खलु। समीचीनं। तर्हि अत्र पश्यन्तु, प्रशास्तृ नाम् इत्यवस्थायां नामी इत्यनेन किम् उच्यते? नामी इत्यनेन उच्यते नामी परतः अजन्तस्य अङ्गस्य दीर्घः स्यात्। समीचीनम्। अजन्तम् अङ्गं किं वर्तते? प्रशास्तृ इति दीर्घं वर्तते। तस्य अन्ते कः वर्तते? ऋ इति वर्णः वर्तते। तस्य वर्णस्य स्थाने कः क्रियते? दीर्घः ऋ इति वर्णः क्रियते, एवं खलु। तर्हि यः वर्तते अत्र स्थाने सः कः वर्तते? ऋ, अर्थात् उः इत्यस्य स्थाने अण, तस्य स्थाने तत्र कः विधीयमानः वर्तते? दीर्घः विधीयमानः वर्तते। सः दीर्घोऽपि ऋवर्णः एव अस्ति खलु, न वा? तत्र सः दीर्घोऽपि ऋ इत्यस्मिन् एव अन्तर्भवति खलु, एवं किल। तर्हि सः दीर्घोऽपि ऋ एव, नाम ह्रस्वस्य एव दीर्घः भेदः सः वर्तते, यः दीर्घः विधीयमानः वर्तते तत्र केन? नामी इत्यनेन। अतः सः दीर्घोऽपि ऋ वर्णः एव वर्तते। ऋ वर्णः तत्र अस्मिन् अन्तर्भवेत् यदि, कस्मिन्? अण प्रत्याहारे यदि सः ऋ वर्णः अन्तर्भवेत् तर्हि सः अपि रपरस्सन् प्रवर्तेत इति। नाम अत्र उः स्थाने, नाम मातृ नाम इत्यत्र उः स्थाने, नाम ऋकारस्य स्थाने, क्षन्तव्यः, प्रशास्तृ नाम इत्यत्र प्रशास्तृ इत्यत्र विद्यमानस्य उः स्थाने, नाम ऋ वर्णस्य स्थाने, प्रशास्तृ इत्यत्र तकारात् परतः यः ऋ वर्णः अस्ति तस्य स्थाने दीर्घत्वेन विधीयमानः यः अण कः? ऋ इत्येव, सोऽपि अण एव खलु। विधीयमानः यः अण सः रपरस्सन् प्रवर्तेत। सः अपि तर्हि रपरस्सन्, नाम रेफं परतः स्वीकृत्य रेफशिरस्कः प्रवर्तेत। तर्हि प्रशास्तॄणाम् इति न स्यात्। किं स्यात्? र, यथा अत्र अस्माभिः अ ऋ अनयोः स्थाने अर् इति विहितः खलु। तर्हि तत्रापि तस्य ऋ इत्यस्य स्थाने विधीयमानः दीर्घः ऋ इति यः अणि अस्ति सः रपरस्सन् प्रवर्तेत। रपरस्सन् यदि प्रवर्तेत तर्हि रूपं कथं स्यात्? प्रशास्तृणाम् प्रशास्तॄणाम् इति रेफः। प्रशास्तॄणाम् अनयोः मध्ये एकः रेफः अपि तत्र अतिरिक्ततया आगच्छेत्। तर्हि प्रयोगः प्रशास्तॄणाम् इति न श्रूयेत, परन्तु कथं श्रूयेत? प्रशास्तॄणाम् इति, नाम ऋ एतस्मात् परतः रेफः अपि तत्र मध्ये स्यात्। स तु रेफः अनिष्टः, नापेक्षितः, एवं खलु। सः रेफः तु अनिष्टः वर्तते, नापेक्षितः। अतः
तत्र सः रेफः अनिष्टः इति कृत्वा एव सूत्रकारेण तत्र तथा रपरसन् सः दीर्घादेशः न प्रयुक्तः। क्व प्रशास्त्रॄणाम् इत्यत्र, परन्तु रेफं विनैव तेन तत्र सः दीर्घादेशयुक्तः प्रयोगः प्रयुक्तः प्रशास्त्रॄणाम् इति। एवं वा न वा? अतः तत्र नाम ऋवर्णः अपि यदि अणप्रत्याहारे अन्तर्भवेत् स च कदा सम्भवेत्? यदि परेण णकारेण अत्र अणप्रत्याहारः स्वीकृतः स्यात् तदैव। नाम अणप्रत्याहारः यदि परेण णकारेण स्वीक्रियेत तर्हि ऋ इत्यपि तस्मिन् अन्तर्भवेत्। तर्हि उः स्थाने नाम ऋकारस्य स्थाने यदा नामी इत्यनेन दीर्घः तत्र विधीयमानः वर्तते, दीर्घरूपः अण यत्र विधीयमानः वर्तते, सः अपि रपरसन् प्रवर्तेत। सः अपि रपरसन् यदि प्रवर्तेत तर्हि अनिष्टः प्रयोगः भवेत्, परन्तु सूत्रकारेण तथा न प्रयुक्तं। सूत्रकारेण किं प्रयुक्तम्? अप्रिन्द्रिच स्वस्त्रीनप्त्रिनेष्टि होत्रिपुत्रिक्षस्य प्रशास्त्रॄणाम् इत्येव प्रयुक्तं। प्रशास्त्रॄणाम् इति न तेन प्रयुक्तम्। अतः सूत्रकारस्य अयं निर्देशः अथवा सूत्रकारेण कृतः प्रयोगः कः? प्रशास्त्रॄणाम् इति निर्देशः एव तत्र ज्ञापकः भवति यत् उरण्रपरः इत्यत्र अण इति पूर्वेण एव णकारेण गृह्यते, परेण णकारेण न गृह्यते, अपि च तत्र त्रयः एव वर्णाः भवन्ति अ इ उ इति। समीचीनम्। इकारस्य उकारस्य तु उदाहरणानि अग्रे द्रक्ष्यन्ते। अत्र तु तत्र एकस्य अकारस्य एव रपरसतः उदाहरणम् अस्माभिः अत्र दृष्टं। तवल्कारः, कृष्णर्थिः तवल्कारः इति च। अतः एतावदुक्त्वा कथयति व्याख्याता प्रशास्त्रॄणाम् इत्यादिनिर्देशात् इत्यलं शेखरे अयं विचारः भवति। परन्तु एतत् सम्बद्धाः अन्येपि विषयाः अस्माभिः किञ्चित् ज्ञाताः, पूर्वं पठिताः। अतः वयं निश्चयेन अत्रापि एतद् अवगन्तुं शक्नुमः एव। समीचीनम्। अत्र अधुना अग्रे कश्चन विचारः आरभ्यते। समीचीनं। यद्यपि एतावान् विषयः अत्र आद्गुणः इति सूत्रस्थः विषयः, अपि च उरण्रपरः इति सूत्रस्थः विषयः च अत्र सम्पन्नतां गतः। एवं किल? ततः अग्रे कथयति पक्षे द्वित्वम् इति। अपि च एतद् मया गतपङ्क्तौ यः निर्देशः उक्तः खलु, सः निर्देशः शेखरात् स्वीकृतः अस्ति इति मया उक्तमेव। न च अत्र पूर्वेण एव णकारेण हि अत्र अण गृह्यते प्रशास्त्रॄणाम् इत्यादि निर्देशात् इति शेखरे एषा चर्चा वर्तते। अतः ततः यथावत् एषा पङ्क्तिः अत्र एतेन उट्टङ्किता वर्तते। इतोपि अधिकविशेषज्ञानाय तु तत्र अस्माभिः शेखरग्रन्थः भवति द्रष्टव्यः। तत्र विस्तरेण तत्र व्याख्यादिषु इतोपि प्रपञ्चितं भवत्येव। भवतु। अग्रे अत्र कः विषयः अस्ति चर्च्यमानः, सः विषयः अस्माभिः अस्ति द्रष्टव्यः। अस्तु। कथयति पक्षे द्वित्वमिति। मूले अचोरहाभ्याम् इति पक्षे द्वित्वम्। क्व तत् कथयति कृष्णर्थिः इत्यत्र उच्यते। अतः व्याख्याता कथयति नाम कृष्णर्धिः इत्यत्र अस्माभिः इदानीं द्वित्वव्यवस्था द्रष्टव्या वर्तते। तत्र द्वित्वादिविधानं कृत्वा कति रूपाणि कृष्णर्धिः इत्यत्र लभ्यन्ते? यथा सुध्युपास्यः इत्यत्र कति रूपाणि अस्माभिः दृष्टानि? 4 रूपाणि दृष्टानि। तथैव अत्रापि कति रूपाणि लभ्यन्ते इति वयम् अग्रे क्रमशः इदानीं ज्ञास्यामः। समीचीनं। तर्हि अग्रे द्वित्वम् उच्यमानं वर्तते। केन उच्यमानं वर्तते? अचोरहाभ्यां 2 इत्यनेन उच्यमानं वर्तते। पाक्षिकं द्वित्वं नाम विकल्पेन तेन द्वित्वं विधीयते किल इति वयं जानीमः।
विकल्पेन द्वित्वम् उच्यमानं वर्तते। तर्हि कथयति नाम क्व कस्याम् अवस्थायां कस्मिन् प्रयोगे द्वित्वचर्चा क्रियमाणा वर्तते इति तु तत्र व्याख्यातारं दृष्ट्वा स्फुटीभविष्यति। पश्यन्तु किं कथयति। रुध धातोः नाम कृष्णर्धिः इत्यस्मिन् प्रयोगे एषा चर्चा नाम कृष्णर्धिः इति प्रयोगसम्बद्धचर्चा एषा वर्तते इत्यर्थः। रुध धातोः क्तिनि कः प्रत्ययः क्रियते? क्तिन् इति प्रत्ययः क्रियते। एवं खलु रुधुः वृद्धौ इत्यादि इति अर्थे यः धातुः वर्तते तस्मात् क्तिन् प्रत्ययः। का स्थितिः लभ्यते? रुध ति क्तिनः ति इति अवशिष्यते। रुध ति। अग्रे कथयति झषस्तथोर्धोधः इति एकं सूत्रम् अग्रे पठिष्यते। तकारस्य धत्वे स्थितिं लिखन्तः भवन्तु। लिखन्ति चेत् उत्तमं, यतः अत्र विचारः किञ्चित् सूक्ष्मः दीर्घश्च अग्रे भविष्यति। अतः तकारस्य धत्वे एवं किल पूर्वं कृष्ण इत्यपि स्थापयन्तु। कृष्ण तदनन्तरं रुध लिखन्तु, तदनन्तरं ति इति लिखन्तु। ऋद्धि इत्यस्य रूपसिद्धिविषये विशेषेण चर्चा क्रियमाणा वर्तते। यतः तत्र सूक्ष्मा बुद्धिः यदि करिष्यते ततः परम् अत्र द्वित्वव्यवस्था अवगम्स्यते। केन? अचोराभ्यां द्वे इत्यनेन। अस्तु। तर्हि रुध इति धातोः क्तिन् प्रत्ययः कृतः किल? का स्थितिः लभ्यते? रुध ति। तत्र अग्रे उक्तवान् झषस्तथोर्धोधः इति तकारस्य धत्वे नाम ति इत्यस्य यः तकारः वर्तते तस्य धकारः भवति। कथं भवति? झषस्तथोर्धोधः इत्यस्य कः अर्थः, किन्निमित्तानि, तत्सर्वम् अग्रे द्रक्ष्यते। सद्यः यथा व्याख्याता वदन्नस्ति तथा लिखन्तः गच्छन्तु, तावदेव। अस्तु। का स्थितिः जाता? रुध धि नाम तकारस्य धकारः विहितः, अतः रुध धि इति लब्धम्। कथयति रिद्धि इति द्विधकारं रूपं स्वाभाविकं। समीचीनं। रुध धि इत्यत्र झलां झषि इत्यनेन पूर्वधकारस्य दकारः खलु विधीयते। यथा सुध्युपास्यः इत्यत्र विहितः धकारस्य दकारः, तद्वत् अत्रापि जष्ट्वेन धकारस्य द इति भवति। अतः रुद् धि मेलनेन रिद्धिः इति जायते। तत्र कथयति इति द्विधकारं रूपं स्वाभाविकं नाम द्विधकारयुक्तं रूपं स्वाभाव्येन अत्र लभ्यते एव। नाम ऋध इति धातोः क्तिन् प्रत्यये सति द्विधकारयुक्तं रूपं। द्विधकारयुक्तस्य रूपस्य प्रयोजनं किं नाम तत्र आन्तं सर्वविधाम् अपि व्युत्पत्तिं प्रदर्श्य नाम सर्वेषामपि सूत्राणां प्रवृत्तेः परं तु सर्वान्ते पूर्वधकारस्य दकारः एव श्रूयते। यद्यपि सः आरम्भावस्थायां तु अस्ति धकारः एव, यतः धातोः तत्र अन्त्यः वर्णः धकारः आसीत्, तस्माच्च तिप्रत्ययः कृतः। तस्य च क्तिनः ति यः अवशिष्टः तस्य तकारस्य धकारः कृतः, एवं खलु। अतः तत्र ऋध धि इति जष्ट्वानन्तरं पूर्वधकारस्य दकारः लभ्यते। वस्तुतः मूलावस्थायां तु तत्र नाम प्रक्रियायां तु तत्र पूर्वं धकारद्वयम् आसीत् इत्यर्थः। समीचीनं। नाम द्विधकाररूपं स्वाभाविकं नाम अत्र प्रकृतेः एकः धकारः प्रत्ययस्य च एकः धकारः अत्र स्वाभाव्येन प्राप्यते एव इत्यर्थः। समीचीनम्। एषा स्पष्टता जाता। अग्रे कथयति तत्र अरादेशे रेफात् परस्य नाम अर् इति आदेशः क्रियते। नाम कृष्ण ऋद्धि इत्यत्र अरादेशः यदा क्रियते तदा का स्थितिः जायते? कृष्णर्द्धि इति नाम कृष्ण र द ध इ इति खलु स्थितिः जायते। र द ध इ इति। समीचीनं। कथयति अरादेशे रेफात् परस्य धकारस्य। रेफात् परतः विद्यमानः धकारः कः? यस्य अस्माभिः जष्ट्वेन दकारः विहितः वर्तते इत्यपि न विस्मरन्तु। समीचीनं। धकारस्य अचोरहाभ्यां द्वे इति कदाचित् द्वित्वम् इत्यर्थः। नाम अचोरहाभ्यां द्वे इत्यनेन कदाचित् द्वित्वं भवति इत्यर्थः। समीचीनं।
तर्हि का स्थितिः जायते? अचोराभ्यां द्वे इत्यनेन द्वित्वं यदि क्रियते तर्हि तेन किम् उच्यते? अचः पराभ्यां रेफहकाराभ्यां परस्य। तर्हि अत्र रेफः यः अस्ति सः किम् अचः परः वर्तते वा इति चेत् कृष्ण र सत्यं णकारोत्तरवर्ती यः अकारः वर्तते ततः परतः एषः रेफः अस्ति एव। अतः कृष्ण र द धि अचः पराभ्यां रेफहकाराभ्यां परस्य यरः किम् एषः धकारात् लब्धः यः दकारः सः यर् प्रत्याहारे अन्तर्भवति वा इत्येतत् सत्यं भवति। अतः तेन तस्य कदाचित् द्वित्वं न कदाचित् नाम इत्यस्य अभिप्रायः नाम पक्षे द्वित्वं भवति। यतः तेनापि विकल्पेन खलु द्वित्वं क्रियते केन? अचोरहाभ्यां द्वे इत्यनेन। तर्हि का स्थितिः जाता? कृष्णर् द ध इ समीचीनं। मध्ये विद्यमानस्य दकारस्य यः पूर्वं धकारः एव आसीत् अतः जष्ट्वानन्तरं यः दकारः तत्र लब्धः वर्तते तस्य कृते उच्यमानम् अस्ति अत्र एवं किं धकारस्य अचोरहाभ्यां द्वे इति कदाचित् द्वित्वम् इत्यर्थः। नाम दरूपः धकारः नाम धकारस्य जष्ट्वेन यः दकारः लब्धः वर्तते तस्य इत्यर्थः। तर्हि का स्थितिः? कृष्णर् द ध इ समीचीनं द्वित्वम् इत्यर्थः। तर्हि इत्यवस्थायां नाम कृष्णर् द ध इ इत्यवस्थायां तत्र सूत्रारम्भः क्रियते। सूत्रञ्च वर्तते एवं कथं? झरो झरि सवर्णे इति अष्टमाध्यायः वर्तते, चतुर्थः पादः वर्तते, पञ्चषष्टितमं सूत्रं वर्तते। तत्र त्रीणि पदानि वर्तन्ते। या स्थितिः अस्माकं सविधे अचोरहाभ्यां द्वे इत्यनेन द्वित्वपक्षे लब्धा वर्तते त्रिधकारयुक्ता तत्रापि पूर्वं विद्यमानधकारद्वयं जष्ट्वानन्तरं द्वित्वकरणेन दकाररूपेण श्रूयमाणं वर्तते अस्माकं सविधे सा पुरतः भवतु। यतः अग्रिमस्य सूत्रस्य तत्रैव प्रवृत्तिः भविष्यति। अतः अन्तिमा स्थितिः एतावता अस्माभिः या चिन्तिता सा स्पष्टतया पुरतः अस्माकं मनसि वा टिप्पणीपुस्तिकायां वा भवतु। तत्र इतोपि तर्हि स्पष्टता यही भविष्यति। यतः तत्रैव अस्माभिः झरोझरि सवर्ण इत्यस्य सूत्रस्य प्रवृत्तिः अस्ति कर्तव्या। समीचीनं कथयति। झरोझरि सवर्णे तत्र प्रथमं पदं किं? झरः। किमन्तम् इति चेत् षष्ठ्यन्तं। समीचीनं। द्वितीयं पदं किं? झरि। किमन्तं पदं? सप्तम्यन्तं पदं। झरः इत्यत्र षष्ठी वर्तते इति कृत्वा तत्र षष्ठीस्थाने योग इति परिभाषा उपतिष्ठते। नाम झरः स्थाने झरि झरि इत्यत्र सप्तमी वर्तते इति कृत्वा तत्र किमेतत् तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषा उपतिष्ठते। अर्थात् झरि परतः इत्यर्थः। नाम झर् वर्णः परतः भवति यदा तदा इति। सवर्णे सवर्णे इति तत्र सवर्ण इति शब्दस्य तत्र सप्तमी विभक्तेः एकवचनं भवति इति। नाम झरि तच्च झरि इत्यस्य विशेषणं भवति। सवर्णश्च नाम कः इति वयं जानीमः। तुल्यास्य प्रयत्नं सवर्णं भवतु। अग्रे कथयति व्याख्यायां झयोः इत्यतः अन्यतरस्याम् इत्यनुवर्तते। समीचीनम्। अन्यतरस्याम् इति च तत्र विभक्तिप्रतिरूपकम् अव्ययं भवति इति अस्माभिः विभक्तिप्रतिरूपकाणाम् अव्ययव्यवस्था अव्ययप्रकरणे पठिष्यते। समीचीनम्। अतः तत्र नाम विकल्पार्थः येन पदेन बोध्यते अन्यतरस्यां तस्य अत्र अनुवर्तनम् अस्ति। नाम वा इति तस्य अर्थः भवति इत्यर्थः। अग्रे कथयति हलोयमायि यमिलोपः इत्यतः हलः इति लोपः इति च अनुवर्तते। अष्टाध्यायी भवतां पुरतः अस्ति एव। अतः गतसूत्राणि कथं कथं क्व च वर्तन्ते तेभ्यः कानि कानि पदानि अत्र स्वीक्रियमाणानि वर्तन्ते अनुवृत्तितया आगच्छन्ति सन्ति तद्वयं स्फुटतया द्रष्टुं शक्नुमः। अतः हलोयमाम् इत्यादिसूत्रात् तत्र हलः इति
अपि च लोपः इति पदद्वयम् अत्र अनुवृत्त्या लभ्यते। तदाह किमाह सूत्रार्थमाह कथमाह हलः परस्य इत्यादिना। अर्थात् मूले सूत्रार्थः द्रष्टव्यः इति व्याख्यातुः परामर्शः। अस्तु, मूले किमुक्तं? मूले उक्तं हलः परस्य नाम हल् अपेक्षितः, हल् नाम व्यञ्जनं, ततः परस्य झरः नाम ततः परः यदि झर्वर्णः भवति तर्हि तस्य झरः स्थाने लोपः भवति। लोपः नाम अदर्शनम् अथवा वर्णस्य अश्रवणं। लोपः भवति। कथं भवति? वा भवति, अर्थात् विकल्पेन भवति। कदा? यदा तस्मात् झरः परतः तत्सवर्णः झरि तत्सवर्णी झर् भवति। तादृशः एव तत्सवर्णः एव झर् प्रत्ययः, झर् वर्णः परतः अपेक्षितः। समीचीनं। कथयति व्याख्याता अग्रे, तदिह रूपत्रयं सम्पन्नम् इत्यतः आह। एवं खलु, नाम त्रीणि रूपाणि अत्र सम्पन्नानि भवन्ति इति। एवं खलु, का स्थितिः अस्माभिः लब्धा आसीत्? कृष्णर् द ध इ। तर्हि अत्र हल् कः वर्तते? रेफः, कृष्णर् र। तदनन्तरं परतः झर् कः वर्तते? दकारः अस्ति वा न वा? तस्मात् तस्य सवर्णः झर्, सवर्णी झर् परतः कः वर्तते इति चेत् दकारः एव। अतः तस्य पूर्वदकारस्य लोपः भवति। अतः कृष्णर् दधि, कृष्णर्थिः इति रूपं भवति। विकल्पेन एतेन लोपः क्रियते। अतः नाम रूपत्रयम् अत्र कथं सम्पन्नं भवति तत् क्रमशः अस्माकं कृते ग्रन्थकारः कथयन्नस्ति इत्यर्थः। समीचीनं। किं कथयति? द्वित्वाभावे इत्यादिना। मूले पश्यन्तु, द्वित्वाभावे लोपे सति एकदम्। एवं खलु, द्वित्वाभावे लोपे सति एकदम् नाम द्वित्वं यत्र न भवति, द्वित्वस्य अभावः, अपि च लोपे सति लोपः यत्र भवति तदा एकधकारः युक्तः एकधकारं युक्तं रूपं लभ्यते इत्यर्थः कथयति। व्याख्यातारं पश्यन्तु। नाम एतावतः पङ्क्तेः अर्थं कथं कुर्वन्नस्ति तत् पश्यन्तु। नाम रेफात् परस्य ऋध इति धात्वन्तस्य धकारस्य अचोरहाभ्यां द्वे इति द्वित्वाभावे, नाम यत्र द्वित्वं न क्रियते, केन? अचोरहाभ्यां द्वे इत्यनेन, यस्य जष्ट्वेन अस्माकं सविधे स्वरूपं लब्धं वर्तते द इति रूपेण। समीचीनम्। अतः तेन यत्र द्वित्वं न क्रियते, द्वित्वाभावे सति झरोझरि सवर्णे इति लोपे च। समीचीनं। झरोझरि सवर्णे इत्यत्र एतेन लोपे सति च तत्र एकधकारयुक्तं रूपम् इत्यर्थः। नाम तत्र पश्यन्तु, नाम रेफात् परस्य नाम ऋध इति धातोः यः धकारः वर्तते तस्य धकारस्य इति कथयति, इति धात्वन्तधकारस्य अचोरहाभ्यां द्वे, तत्र जष्ट्वानन्तरमपि तस्य नाम तत्र यर्त्वं भवति। जष्ट्वात् पूर्वमपि सः यरि अन्तर्भवत्येव। अतः अचोरहाभ्यां द्वे इत्यनेन द्वित्वे कर्तव्ये तस्य धकारत्वमपि स्वीकर्तुं शक्यते। समीचीनम्। अतः कथयति, रेफात् परस्य ऋध इति धकारस्य ऋध इति धात्वन्तस्य धकारस्य अचोरहाभ्यां द्वे इति द्वित्वाभावे, नाम यत्र द्वित्वं न भवति, झरोझरि सवर्णे इति लोपे च सति, नाम झरोझरि सवर्णे इत्यनेन यदा तस्य लोपः क्रियते। समीचीनम्। यदि दकारः कृतः तदापि तत्र ततः परतः तस्य सवर्णी झर् अस्ति एव खलु। चिन्तयन्तु, जष्ट्वं कृतं तर्हि का स्थितिः? कृष्णर् दधि। एवं खलु। उभयोः आभ्यन्तरप्रयत्नः समानः, उभयोः उच्चारणस्थानं समानम्। अतः तत्र परतः यः धकारः वर्तते सः तस्य जष्ट्वानन्तरमपि सवर्णतां भजते एव। समीचीनं। यदि तु यथासङ्ख्यनियमः स्वीकर्तव्यः तर्हि तु आदौ धकारः एव तत्र भवति, तत्र परतः झर् न, तर्हि तत्र परतः
आदौ यः झरवर्णः वर्तते स एव तर्हि परतः अपि अपेक्षितः भवति। तर्हि तु अत्र जष्टुम् अनन्तरं कर्तव्यम् इत्यर्थः। समीचीनम्। अस्तु, तर्हि धात्वन्तयकारस्य अचोरहाभ्याम् इति द्वित्वाभावे, एवं खलु, नाम यस्मिन् पक्षे द्वित्वं न भवति, द्वित्वाभावे सति झरो झरि सवर्णे इति लोपे च सति, नाम हलः परस्य झरः लोपः स्यात् सवर्णे झरि परतः इति यद् अधुनैव पठितं, तेन लोपे सति एकधकारयुक्तं रूपम् इत्यर्थः। तर्हि कृष्णर्धिः इत्येव, न तु कृष्णर्धिः इति। तर्हि एकधकारयुक्तं रूपमेव तत्र श्रोष्यते, कृष्णर्धिः तावदेव। सः अपि प्रयोगः साधुः एव इत्यर्थः। समीचीनम्। मूले अग्रे कथयति असतीति। मूले पश्यन्तु किमुच्यते। असति लोपे द्वित्वलोपयोर्वा द्विधम्, नाम यत्र लोपः न भवति अपि च द्वित्वम् अपि भवति लोपोऽपि भवति, तत्र द्विधकाररूपं युक्तं रूपं लभ्यते। तत् कथयति अग्रे। व्याख्यातारं पश्यन्तु। द्वित्वाभावे इत्यनुकृष्यते, नाम तत्र असति लोपे नाम द्वित्वस्य अभावे अनुकृष्यते, नाम गतपङ्क्तौ यद् उक्तं किं द्वित्वाभावे इति, सः अर्थः इत्यर्थः। केन? अचोरहाभ्यां द्वे इत्यनेन यस्मिन् पक्षे द्वित्वं न क्रियते, द्वित्वाभावे, नाम कथयति अग्रे स्पष्टीकुर्वन् कथयति। तस्यैव ऋधेर्धकारस्य, नाम ऋधधातोः यः धकारः वर्तते तस्य द्वित्वाभावे, नाम द्वित्वं यस्मिन् पक्षे न भवति तस्मिन् पक्षे लोपे च सति, नाम लोपः अपि यत्र न भवति, एवं खलु, नाम यस्मिन् पक्षे द्वित्वं न भवति यस्मिन् पक्षे लोपः अपि न भवति, तत्र तु द्विधकारयुक्तं रूपं लभ्यते एव इत्यर्थः। नाम कृष्णर्दधि, नाम पूर्वधकारस्य जष्ट्वेन द्विधकारयुक्तं रूपं तद्भवति इत्यर्थः। समीचीनं। तद् कथयति। तथा तस्यैव, तत्र पुनः उक्तं खलु मूले किं द्वित्वलोपयोर्वा, नाम तस्यैव ऋधेर्धकारस्य द्वित्वे लोपे च सति, नाम द्वित्वं कुर्मः तदनन्तरं लोपं कुर्मः, केन? झरो झरि सवर्णे इत्यनेन। अतः लोपे च सति द्विधकारमेव रूपम् इत्यर्थः, नाम द्विधकारयुक्तं रूपमेव पश्चादपि लभ्यते इत्यर्थः। समानः एव विषयः इत्यर्थः। समीचीनम्। इति द्वितीयं रूपं साधितम्। अग्रे कथयति। सति, सतीति, नाम मूले पश्यन्तु। सति द्वित्वे लोपे च असति, नाम द्वित्वमपि क्रियते लोपः अपि न क्रियते, एवं खलु। लोपे च असति, न सति असति, लोपे च असति त्रिधं, तत्र कथयति। नाम तस्यैव ऋधेर्धकारस्य, नाम ऋध इति धातोः यः धकारः वर्तते तस्य द्वित्वे सति, नाम द्वित्वं यदि कुर्मः तदा द्वित्वे सति लोपे च असति, नाम अपि च यस्मिन् पक्षे लोपोऽपि न भवति, केन? एतेन झरो झरि सवर्णे इत्यनेन। समीचीनं। तत्र तु त्रिधकारं रूपं लभ्यते इत्यर्थः। अतः तत्र कृष्णर्दधि, कृष्णर्दधि इति प्रयोगः भवति इत्यर्थः। एवञ्च त्रीणि रूपाणि अत्र लभ्यन्ते इति कथयति। अतः एकामेकामपि पङ्क्तिं भवन्तः टिप्पणीपुस्तिकायां संस्थाप्य तस्याः पङ्क्तेः समन्वयनं कृत्वा कथं अत्र रूपाणि लभ्यन्ते इति यदि पश्यन्ति तर्हि काचित् स्पष्टता अत्र बुद्धौ जायते इत्यर्थः। समीचीनम्। अस्तु, अग्रे किं कथयति तत् पश्यामः। यद्यपि द्विधपक्षे प्रथमधकारस्य त्रिधपक्षे मध्यमधकारस्य च झलां झषि इति जष्ट्वेन दकारः भवति, तथापि प्रक्रियाभिप्रायेण भूतपूर्वगत्या वा द्विधत्वं त्रिधत्वं चेति न दोषः इति। एवं खलु। नाम सर्वत्र यत्र जष्ट्वविधानानन्तरं यत्र दकारोऽपि लभ्यते तत्रापि ग्रन्थकारेण तत्र द्विधं त्रिधम् इत्येव सर्वत्र उक्तं। यद्यपि तत्र
वस्तुतः धकारः तत्र द्वौ धकारौ अथवा त्रयः धकाराः तु कुत्रापि न स्तः, तत्र तु आदौ एव जष्त्वं प्रवर्तते, नाम तस्य पूर्वधकारस्य तत्र दकारः लब्धः भवति इति। तथापि सर्वत्र द्विधं त्रिधम् इति व्यवहारः यः व्याख्यात्रा कृतः, सः व्यवहारः प्रक्रियाभिप्रायेण, नाम वस्तुतः तत्र प्रक्रिया एवम् आरब्धा, नाम धातोः मूले तु धकारः एव अस्ति, पश्चात् तस्य जष्ट्वादिना धकारः लब्धः इत्यर्थः इति एकं कारणम्। अपि च कथयति भूतपूर्वगत्या वा, नाम भूतपूर्वगतिः का, नाम मूलावस्था का आसीत् तस्य, कस्य, यः जष्ट्वानन्तरं दकाररूपेणापि श्रूयमाणः वर्तते, तस्य मूल अवस्था तु ऋध इत्यत्र धकारत्वेन एव आसीत्, एवं खलु। तथा पश्यामः चेत् ति इत्यत्र धकारत्वेन मूलावस्था नासीत्, तत्र तु तत्र झषस्तथोर्धोधः इत्यनेन धकारः लब्धः वर्तते। अतः तदेव प्रक्रियाभिप्रायेण एव तत्र त्रिधत्वम् इत्यादीनि वचनानि उक्तानि मूले ग्रन्थकारेण। अतः एव मया तत्र भवतां कृते पङ्क्तीनां व्याख्यावसरे आदौ एव उक्तं, नाम एषः यः धकारः अत्र उच्यमानः वर्तते, सः दकारः कुतः, यथा जष्ट्वानन्तरं सः दकारत्वेन एव लभ्यते, यद्यपि मूलावस्थायां तु सः धकारः एव इति पूर्वम् उक्तमेव। समीचीनम् इति अभिप्रायः अस्ति अस्याः पङ्क्तेः। पुनः पठन्तु एकवारं। यद्यपि द्विधपक्षे, नाम द्विधम् इति यत् उपरि उक्तं मूले, प्रथमधकारस्य अपि च त्रिधपक्षे मध्यमधकारस्य, नाम मध्ये विद्यमानः यः धकारः तस्य च झलान् झस् झसि इति जष्ट्वेन दकारः भवत्येव, एवं खलु। तथापि प्रक्रियाभिप्रायेण एषा पङ्क्तिः मया व्याख्याता एव, नाम प्रक्रिया तत्र मूलतः एवम् आगच्छन्ती भवति इति अभिप्रायेण भूतपूर्वगत्या वा द्विधत्वं त्रिधत्वं च इति न दोषः, नाम द्विधत्वं त्रिधत्वम् इति यद् मूले उक्तं, एकधं द्विधं त्रिधम् इति यद् मूले उक्तं, सः तत्र न दोषाय, तत्र दोषः नास्ति, तत्र अभिप्रायः अस्माभिः ग्राह्यः इत्यर्थः। समीचीनम् इति कृष्णर्थिः इत्यत्र द्वित्व सहिता व्यवस्था काचित् अत्र अस्माकं कृते बोधिता ग्रन्थकारेण। एवं कृष्णर्थिः इत्यत्र त्रीणि रूपाणि साधितानि, एवं तवल्कारः इत्यत्र चत्वारि रूपाणि भवन्ति। तानि कथं भवन्ति, तानि इदानीम् अग्रे क्रमशः वक्ष्यन्ते। व्याख्याक्रममेव अनुसरामः। कथयति अथ तवल्कारः इत्यत्राह, नाम तवल्कारः इत्यस्मिन् प्रयोगे आह नाम कथयति, किं कथयति तद् वदति। यणः इति, नाम उपरि यण इति पञ्चमी, मय इति षष्ठी इति पक्षे, तत्र अनचि च सुध्युपास्य इति रूपपठनवेलायां यणोमयो द्वे वाच्ये तत्र अस्माभिः मयः इति पञ्चमी, यणः इति षष्ठी, एवं रीत्या तत्र अर्थः कृतः। तस्य वार्तिके, तस्य वार्तिकस्य विद्यमानानां पदानाम् एवं तत्र विभक्तिनिर्देशः कृतः। तस्य विपरीताः अपि पक्षः कश्चन वर्तते। तत्र मयः इति पञ्चमी स्वीकृता, यणः इति षष्ठी स्वीकृता, अत्र विपरीतः पक्षः अपि तत्र स्वीक्रियते प्रयोगानुरोधेन एव। अतः अत्र यणः इति पञ्चमी वर्तते, मयः इति षष्ठी वर्तते। नाम तत्र यथा वार्तिकं व्याख्यातं, वार्तिकव्याख्यानाय यथा विभक्तिनिर्देशः तत्र स्वीकृतः, ततः विपरीतः एव अत्र विभक्तिनिर्देशः स्वीक्रियमाणः वर्तते। समीचीनं कथयति इति पक्षे ककारस्य द्वित्वम् इति न तद् व्याख्यातारं पश्यन्तु। यण इति यणः परस्य मयो द्वित्वम् इति व्याख्याने, पूर्वं कथं व्याख्यानमासीत्, मयः परस्य यणो द्वित्वं सुध्युपास्यः इत्यत्र। अत्र तु यणः परस्य मयो द्वित्वं, यणः परस्य इति अर्थः कुतः लब्धः, यदा यणः इत्यत्र पञ्चमी आश्रिता, तस्मादित्युरस्य इति परिभाषायाः आश्रयणेन मयो द्वित्वं नाम मय प्रत्याहारस्थस्य वर्णस्य द्वित्वम् इति व्याख्याने ककारस्य द्वित्वं, नाम तवल्कारः इत्यत्र यः ककारः अस्ति तस्य द्वित्वं भवति। तर्हि पश्यन्तु, तवल्कारः किम्, अत्र विद्यमानः ककारः यणः परतः वर्तते वा,
टिप्पणीपुस्तिकायां विलिख्य पश्यन्तु, अथवा मनष्टिप्पणीपुस्तिकायां विलिख्य पश्यन्तु। तर्हि पश्यन्तु विलिख्य, किम् अयं ककारः यणः परः वर्तते वा इति चेत् वर्तते। तवल्कारः ल इति यणि भवति, तस्मात् परतः सः, तस्मात् यणरूपात् लकारात् परतः ककारः अस्ति। समीचीनम्। अपि च अयं ककारः किं मयि प्रत्याहारे अन्तर्भवति वा इति चेत् सत्यं, मयि प्रत्याहारे अस्य अन्तर्भावः भवति। कपै एतावत्पर्यन्तं मयि प्रत्याहारः भवति इति तस्य, सः मयि अपि अस्ति, सः मयि अस्ति, अतः तस्य द्वित्वं भवति। केन? यणो मयो द्वे वाच्ये इत्यत्र विभक्तिभेदेन। अस्तु, तर्हि मयः द्वित्वम् इति व्याख्याने ककारस्य द्वित्वं समीचीनम्। एवं किल? तदेव मूले कथयन् अस्ति खलु, यण इति पञ्चमी, मय इति षष्ठी इति पक्षे ककारस्य द्वित्वम्। अग्रे मूले किमुक्तं? लकारस्य तु अनचि च इति तत्र व्याख्याता कथयति। लकारस्य तु अनचि च इति द्वित्वम् इति भवति वा? पश्यन्तु। अचः परस्य तवल्कारः, तवल् ल इति, सः अचः परः वर्तते वा? अस्ति। अचः परस्य यरो द्वे वा स्तः, ल इति यरि अन्तर्भवति वा इति चेत् अन्तर्भवति। द्वे नाम द्वित्वं भवति, द्वे वा स्तः, न तु अचि, ततः परतः अच् अस्ति वा? नास्ति, अतः लकारस्यापि अनचि च इत्यनेन द्वित्वं भवति। समीचीनं। मूले उक्तं तेन तवल्कारः इत्यत्र रूपचतुष्टयं भवति इति। नाम यणोमयो द्वे वाच्ये इत्यनेनापि विकल्पेन मयः तत्र द्वित्वम् उच्यते। अनचि च इत्यनेनापि तत्र ककारस्य लकारस्य विकल्पेन द्वित्वम् उच्यते। अतः उभयोः अपि विकल्पेन रूपचतुष्टयं लभ्यते इत्यर्थः। तत्र काचित् प्रसिद्धा, नाम काचित् कारिका दीक्षितेन अत्र निर्मिता, तां कारिकाम् अवगच्छन्तः वयं कथम् अत्र रूपचतुष्टयं भवति। अनचि च यणोमयो द्वे वाच्ये इत्याभ्यां विकल्पेन यद्द्वित्वम् उच्यते, तद् वैकल्पिकं द्वित्वं पुरस्कृत्य कथं प्रकृते रूपचतुष्टयं लभ्यते, तदर्थं कारिकां स्वीकृत्य व्याख्यानम् अग्रे करिष्यति। कारिका तु एवं भवति। द्वित्वं लस्यैव कस्यैव नोभयोरुभयोरपि तवल्कारादिषु बुधैः बोध्यं रूपचतुष्टयम्। एवं सरले अनुष्टुवृत्ते तत्र एषा कारिका निबद्धा वर्तते। समीचीनम्। अस्तु, द्वित्वविधायकं द्वयमपि शास्त्रं वयं जानीमः। अतः क्रमशः कारिकायाः तत्र व्याख्यानं करिष्यते। तत्र मूले उक्तं तेन इति, तत्र व्याख्याता कथयति लकारककारयोः द्वित्वविकल्पेन इत्यर्थः इति कथयति। समीचीनम्। अग्रे किं कथयति तत् पश्यन्तु। द्वित्वं लस्य एव इति, अर्थात् तस्य व्याख्यानं करोति। लकारस्य द्वित्वे ककारस्य च द्वित्वाभावे, ककारस्य द्वित्वाभावे च सति, एवं खलु। लकारस्य द्वित्वं केन? अनचि च। ककारस्य द्वित्वाभावपक्षः केन? यणोमयो द्वे वाच्ये इत्यनेन च सति द्विलकारम् एकककारं च प्रथमं रूपम् इत्यर्थः। कस्य? द्वित्वं लस्यैव कस्यैव, एवं खलु। द्वित्वं नाम द्वित्वं लस्य एव, न तु ककारस्य इत्यर्थः। एवकारेण किं नाम ल इत्यस्य एव द्वित्वं, न तु ककारस्य इत्यर्थः। यतः ककारस्य द्वित्वाभावः तत्र यणोमयो द्वे वाच्ये इत्यनेन अस्ति एव, एकः पक्षः यत्र द्वित्वं न भवति। अतः द्विलकारं नाम यस्मिन् लकारद्वयं भवति अपि च एकः ककारः भवति, लिखन्तः गच्छन्तु इति प्रथमं रूपं सम्भवति, प्रथमं रूपं सिद्ध्यति इत्यर्थः। पुनः किम् उक्तम् अग्रे? कस्यैव, नाम ककारस्य द्वित्वे केन? यणोमयो द्वे वाच्ये इत्यनेन। लकारस्य द्वित्वाभावे, परन्तु यकारस्य द्वित्वं यस्मिन् पक्षे न भवति, केन? अनचि च इत्यनेन। तर्हि कीदृशं रूपं लभ्यते? द्विककारं नाम द्वौ ककारौ यस्मिन् रूपे भवतः एकलकारञ्च रूपं लभ्यते। अतः तावल
ककारः इति रूपं लभ्यते। इतः पूर्वं कीदृशं रूपं लब्धं? द्वित्वं लस्यैव, नाम लकारस्यैव तत्र द्वित्वं। तत्र रूपं कथं? तवललकारः। अत्र कथं रूपं? द्विककारम् एकलकारं तवलकारः इति रूपं द्वितीयं लभ्यते इत्यर्थः। एकलकारञ्च द्वितीयं रूपम् इत्यर्थः। पुनः गच्छन्तु कारिकां प्रति। नोभयोरिति उभयोरपि द्वित्वं न, यतः उभाभ्यामपि द्वित्वाभावः खलु उच्यते। एकत्र द्वित्वं भवति, अपरत्र द्वित्वं न भवति, वा न वा? नाम यत्र अनिचि च इत्यनेन लकारस्यापि द्वित्वं नास्ति, अपि च अयणोमयो द्वे वाच्ये इत्यनेन यत्र ककारस्यापि द्वित्वं नास्ति। तस्य व्याख्यानं कथयति लकारककारयोः उभयोः अपि द्वित्वाभावे, नाम लकारस्यापि ककारस्यापि इति द्वयस्यापि यस्मिन् पक्षे द्वित्वं न भवति तादृशद्वित्वाभावे एकलकारम् एकककारं तृतीयं रूपम् इत्यर्थः। तत्र तस्मिन् प्रयोगे तवल्कारः इति एकलकारयुक्तम् एकककारयुक्तं च रूपं सिद्ध्यति इत्यर्थः। समीचीनम्। इति तु कस्य व्याख्यानं? नोभयोः इत्यस्य एव व्याख्यानम् इति तृतीयं रूपं लब्धम् अस्ति। इदानीं तत्र द्वितीयपादे पुनः अग्रे किम् उक्तम्? उभयोरपि, नाम द्वयोः अपि यत्र द्वित्वं भवति, केन? अनचि च यणोमयो द्वे वाच्ये इत्यनेन च। तर्हि तत्र किं भविष्यति? ककारस्यापि द्विः श्रवणं भविष्यति, लकारस्यापि द्विः श्रवणं भविष्यति। तत् कथयति अग्रे। लकारककारयोः उभयोरपि द्वित्वे द्विलकारं द्विककारं चतुर्थं रूपम् इत्यर्थः। अतः तत्र तवललककारः इति चतुर्थं रूपं लभ्यते इत्यर्थः। ततः कथयति तवल्कारादिषु इति। द्वितीयां पङ्क्तिं पश्यन्तु। तवल्कारादिषु बुधैः बोध्यं रूपचतुष्टयम्। आदिना तत्र किं गृह्यते? ममल्कारादिसङ्ग्रहः इत्यपि ग्राह्यं। यथा तवल्लुकारः इति प्रयोगः सम्भवति, तद्वत् मम लकारः इत्यपि प्रयोगः सम्भवति इत्यर्थः। समीचीनं। तत्र केवलस्य शब्दस्य एव व्यत्यासः वर्तते, अथवा पदगतव्यत्यासः एव वर्तते। तव स्थाने यदि मम इत्यस्यापि प्रयोगं कुर्मः तर्हि तत्र आद्गुणः इति सूत्रादारभ्य तत्र उरण्रपरः इति वा भवतु, तत्र उरण्रपरः इत्यनेन अलादेशप्रसङ्गो वा भवतु, अथवा यणोमयो द्वे वाच्ये इत्यत्र विभक्तिभेदेन, नाम यणः इत्यत्र पञ्चमीम् आदाय मयः इत्यत्र षष्ठीं च आदाय तत्र विकल्पेन ककारस्य द्वित्वप्रसङ्गो वा भवतु, अथवा तत्र अनचि च इत्यनेन तत्र ममल्कारः इत्यत्र लकारस्य द्वित्वप्रसङ्गो वा भवतु। तेषु सर्वेषु अपि प्रसङ्गेषु सर्वत्रापि ममल्कारः इत्यत्र साम्यमेव भवति, नास्ति किञ्चिदपि तत्र व्यत्यासः। समीचीनम्। एवञ्च तत्र तवल्कारः इत्यादिषु प्रयोगेषु चत्वारि यानि रूपाणि सम्भवन्ति, तानि रूपाणि एतया रुचिरया कारिकया तत्र दीक्षितेन अस्माकं कृते बोधितानि। यद्यपि तत्र अनिचित तवल्कारः इत्यादिभिः यत् सिद्ध्यति, या विवक्षा अपेक्षिता सा विवक्षा पूर्तिं गच्छति तावदेव विवरणेन, परन्तु तदेव व्याख्यातुः नाम ग्रन्थस्य कर्तुः इदं वैशिष्ट्यं। सः तत्र ग्रन्थम् इतोपि रुचिरम् अथवा व्यवस्थितं कर्तुं तथा तत्र एवं रीत्या तत्र कारिकाणामपि निर्माणं करोति इत्यर्थः। एवञ्च वस्तुतः एतावत्पर्यन्तं तत्र आद्गुणः इत्यस्य प्रपञ्चं तत्र अस्माभिः तत्र वयं समापितवन्तः। तत्र आद्गुणः इत्येतत् सम्बद्धाः मुख्याः विचाराः सर्वेपि अस्माभिः अत्र कृताः। अपि च एकः विषयः भवत्सु श्रोतृषु मुख्यतया कः वक्तुम् इष्यते इति चेत्, सत्यम् अस्माभिः सिद्धान्ताः तु ग्रन्थस्य पठनेन
ज्ञायमानाः वर्तन्ते। परन्तु एतेषां सिद्धान्तानां प्रयोगः विनियोगः अपि कर्तव्यः। तदर्थं भवद्भिः अथवा अस्माभिः महाकाव्यानि काव्यानि वा ग्राह्यानि, तेषु काव्येषु कृतानां शब्दानां व्युत्पादनं कर्तव्यं। व्याकरणाध्ययनेन सह यदि तदपि किञ्चित् कुर्मः, यतः अन्यथा किं भवति, पुस्तके नाम व्याकरणपठनसमये पुस्तके यानि उदाहरणानि भवन्ति तेषु उदाहरणेषु एव अस्माकं बुद्धिः तत्रैव सीमिता भवति। ततः अग्रे अथवा ततः बहिः यदि किमपि नूतनम् उदाहरणान्तरम् अस्माभिः यदि श्रुतं स्यात्, तत्र सहजतया बुद्धिर्न प्रसरति। बुद्धौ ते विचाराः पठिताः उपस्थिताः न भवन्ति। अतः निश्चयेन एव यदि व्याकरणे दार्ढ्यं सम्पादनीयं तर्हि गीताश्लोकाः वा रामायणश्लोकाः वा कालिदासश्लोकाः वा कवीनां तत्र काव्यानि यानि सन्ति तत्र एकस्य वा श्लोकस्य एकस्मिन् सप्ताहे वा व्युत्पादनं कुर्वन्तु, चिन्ता नास्ति। परन्तु तत्र अन्विष्य अस्य सन्धेः किम् उदाहरणं क्व प्रवृत्तम् अथवा यथाक्रमं यथा सूत्र तत्र काव्येषु प्रयुक्तं भवति तत्क्रमम् आदाय वयं तत्र स्पष्टता व्याकरणस्य पठितस्य दार्ढ्यं प्रयोगेषु कर्तुं शक्नुमः। भवतु। एतावान् विशेषः अद्य विषयः पठितः। अग्रिमं विषयम् आदाय वृद्धिसन्धिम् आदाय वयम् अग्रिमे पाठे उपस्थिताः भवामः। अद्य तावत् अत्रैव पाठोऽयम् उपसंह्रियते। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अस्माकं क्रमस्य 31 पाठः अच्सन्धिप्रकरणस्य सम्पन्नतामगात्। अग्रिमे पाठे पुनः मिलामः। नमः सर्वेभ्यः श्रोतृभ्यो भवद्भ्यः।